ॐ श्रीमद्भगवद्गीता। ॐ श्रीमद्भगवद्गीता। एकादशोऽध्यायः। एकादशोऽध्यायः। विश्वरूपसन्दर्शनयोगः। विश्वरूपसन्दर्शनयोगः। अर्जुन उवाच। अर्जुन उवाच। मदनुग्रहाय परमं। मदनुग्रहाय परमं। गुह्यमध्यात्मसंज्ञितं। गुह्यमध्यात्मसंज्ञितं। यत्त्वयोक्तं वचस्तेन। यत्त्वयोक्तं वचस्तेन। मोहोऽयं विगतो मम। मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां। भवाप्ययौ हि भूतानां। श्रुतौ विस्तरशो मया। श्रुतौ विस्तरशो मया। त्वत्तः कमलपत्राक्ष। त्वत्तः कमलपत्राक्ष। माहात्म्यमपि चाव्ययम्। माहात्म्यम् अपि चाव्ययम्। एवमेतद्यथार्थत्वम्। एवमेतद्यथार्थत्वम्। आत्मानं परमेश्वर। आत्मानं परमेश्वर। द्रष्टुमिच्छामि ते रूपम्। द्रष्टुमिच्छामि ते रूपम्। ऐश्वर्यं पुरुषोत्तम। ऐश्वर्यं पुरुषोत्तम। मन्यसे यदि तच्छक्यं। मन्यसे यदि तच्छक्यं। मया द्रष्टुमिति प्रभो। मया द्रष्टुमिति प्रभो। योगेश्वर ततो मे त्वं। योगेश्वर ततो मे त्वं। दर्शयात्मानमव्ययम्। दर्शयात्मानमव्ययम्। श्रीभगवानुवाच। श्रीभगवानुवाच। पश्य मे पार्थरूपाणि। पश्य मे पार्थरूपाणि। शतशोधसहस्रशः। शतशोधसहस्रशः। नानाविधानि दिव्यानि। नानाविधानि दिव्यानि। नानावर्णाकृतीनि च। नानावर्णाकृतीनि च। अर्जुन उवाच। मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया। त्वत्तः कमलपत्राक्ष माहात्म्यम् अपि चाव्ययम्। एवमेतद्यथार्थत्वम् आत्मानं परमेश्वर। द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो। योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच। पश्य मे पार्थरूपाणि शतशोधसहस्रशः। नानाविधानि दिव्यानि नानावर्णाकृतीनि च।